సరే అక్కడ सकल देव्योर्न प्रतिष्ठते यो मन्ने देव्याः ध्रुवन्ते राजावरणो ध्रुवन्देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निस्वराष्ट्रन्दारजतां ध्रुवम् अयं मुहूर्तः शुभमुहूर्तो हस्तु राजाधिराजाय प्रण्यसाहिने नमो वयं नमः ओम तद्ब्रह्म ओम तद्वायुः ओम तदात्मा ओम तत्सत्योदेवायां विश्वमूर्तयो स्वाम्यज्ञस्त्वं वरङ्कारस्त्वमिन्द्रस्त्वं रुद्रस्त्वं कृष्णत्वं ब्रह्मत्वं प्रजापतिः त्वं दधातः भोज्योतिरसोमृतं ब्रह्मभूर्भवश्वरम् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्मादिपतिर्ब्रह्मणोदिपतिर्ब्रह्मा शिवो मे अस्तु तदा शिवो चतुरहस्तं वासमङ्कुशधारिणीं तदन्यं वरदं हस्ते प्राणं मूषकद्वयं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवातदं रक्तगन्धारलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्तानुकम्पिनं देवं जगन्तः कपिलः गजकर्णिकः लम्बोदरः विकटः विघ्नराजः गणाधिपः धूमकेतः गणाध्यक्षः बालचन्द्रः गजाननः वक्रतुण्डः शूर्पकर्णः हेरम्बः स्कन्दपूर्वजः षोडश एतानि नामानि यत्पठेत् शृणुयादपि विद्या बृहस्पति प्रसूदास्थानं चन्दकुम्मसः परं मनोरथकरं पुत्रपौत्रप्रवर्धनं शांतिप्रियश्च मे वरदानकल्पोक्त